ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ ಗುರುವಾರವನ್ನು ಬೃಹಸ್ಪತಿ ವಾರ ಅಂತ ಕೂಡ ಕರೆಯುತ್ತಾರೆ ಬೃಹಸ್ಪತಿ ಗುರುಗಳ ಒಂದು ಸರಳ ಮಂತ್ರವನ್ನು ನಾವು ಇಂದಿನ ವಿಡಿಯೋದಲ್ಲಿ ಕೇಳುವ ಗುರುಗಳ ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿದ್ರೆ ಗುರುಬಲ ಬರ್ತದೆ ಭಕ್ತಿ ಹೆಚ್ಚಾಗ್ತದೆ ಧರ್ಮದ ದಾರಿಯಲ್ಲಿ ನಡೆಯುವ ಸದ್ಬುದ್ಧಿ ಬರ್ತದೆ ಮನಸ್ಸಿನಲ್ಲಿ ಒಳ್ಳೆ ವಿಚಾರಗಳು ಬರ್ತವೆ ಮತ್ತು ನಕಾರಾತ್ಮಕ ವಿಚಾರಗಳು ಓಡಿ ಹೋಗ್ತವೆ ಬೃಹಸ್ಪತಿ ಹೆಸರಿಗೆ ಎರಡು ಅರ್ಥಗಳಿವೆ ಮೊದಲನೇ ಅರ್ಥ ದೇವತೆಗಳ ಗುರುಗಳಾದ ಗುರು ಬೃಹಸ್ಪತಿಯರ ಹೆಸರು ಮತ್ತು ಎರಡನೇ ಅರ್ಥ ಈ ಜಗತ್ತಿನಲ್ಲಿರುವ ಸಸ್ಯಗಳು ಅಂತ ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಕಾಂಚನ ಎಂದರೇನು ಅಂತ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಸಿ ಬಂಗಾರ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ದೇವರೆಡ್ಡಿ ಸುಜಾತ ಅವರೇ ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ ಇವರಲ್ಲಿ ಯಾರು ಗುರುಗಳು ಎ ಶ್ರೀಕೃಷ್ಣ ದೇವರು ಬಿ ಸಾಯಿಬಾಬಾ ಸಿ ದತ್ತಾತ್ರೇಯ ಸ್ವಾಮಿ ಡಿ ಎಲ್ಲರೂ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಬೃಹಸ್ಪತಿ ಗುರುಗಳ ಮಂತ್ರವನ್ನು ನೂರ ಎಂಟು ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಬೃಹಸ್ಪತಯೇ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಚಾನೆಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ आल् अनो आप्शन no सिलेक्ट् no मां बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ॐ श्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ॐ ीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः <mí> बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ <míiftshak> बुद्धिभूतं वो त्रिलोकेशं तं नमामि बृहस्पतिं ॐ नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ॐ ीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ॐ ीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि ॐ ॐं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ॐ ्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ॐ ीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि ॐ ॐं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ॐ ीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ॐ ीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ॐ ीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ॐ ीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि ॐ ॐं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि ॐ ॐं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ॐ ीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ॐ ीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि ॐ ॐं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि ॐ ॐं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ॐ ीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ॐ ीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि ॐ ॐं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ॐ ीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ॐ ीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं ॐ ह्रीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ीं नमः ॐ बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ॐ ह्रीं नमः